कथा वञ्चकः बकः कुत्रचित् अरण्यप्रदेशे एकः सरोवरः आसीत् तत्र बहवः जलचरः आसन् कश्चन बकः अपि तत्र बहुकालतः वसतिस्म कालान्तरे सः बकः वृद्धः अभवत् ವಾರ್ಧಕ್ಯ ಕಾರಣತಃ ಸಹ ಮತ್ಸ್ಯಾನ್ ಗ್ರಹೀತು ಅಪಿ ಅಸಮರ್ಥ ಅಭವತ್ ಇದಾನೀಂ ಕಥಂ ಆಹಾರ ಸಂಪಾದನೀಯ ಇತಿ ಚಿಂತೆಯನ್ ಸಹ ಏಕಂ ಉಪಾಯಂ ಅನ್ವಿಷ್ಟವಾನ್ ಸರೋವರಸ್ಯ ತೀರೆ ಸ್ಥಿತ್ವ ಅಶ್ರೂಣಿ ಮುಂಚನ್ ಸಹ ರೋದನಂ ಆರಬ್ಧವಾನ್ ತದಾ कश्चन कर्कटकः तस्य समीपम् आगत्य पृष्ठवान् मामा किमर्थं भवान् रोदनं करोति इति तदा बकः उक्तवान् अद्य दैवतज्ञ मुखतः अहम् एकां दुर्वार्ताम् श्रुतवान् इतत्परं द्वादशवर्षपर्यन्तम् अत्र अनावृष्टिः भविष्यति इति अस्माकं सरोवरे किञ्चिदैवजलं अस्ति शीघ्रमेव तदपि शुष्कं भविष्यति तदा मम बांधवाः भवन्तः सर्वे अपि मृताः भविष्यन्ति किला इति मम अतीव दुःखम् इति तत श्रुत्वा कर्कटकः ताम वार्पां अन्यजलचरान् निवेदितवान् ते सर्वे अपि भीताः सन्थः बकस्य समीपम् आगतवन्तः विनयेन तं पृष्टवन्तः माम अस्माकं प्राणरक्षणार्थं कोपि उपायः अस्ति किम् इति तदा बकः उक्तवान् इतः किञ्चित् दूरे अन्यः कश्चन सरोवरः अस्ति तत्र प्रभूतं जलम् अस्ति तत् कदापि शुष्कं न भविष्यति यदि भवन्तः मम पृष्ठम् आरोहन्ति तर्हि अहं भवतः सर्वान् तत्र नयामि इति

कर्कटकः दूरादेव शिलायाम् पतितानि अस्थीनि दृष्ट्वा बकस्य दुरालोचनां ज्ञातवान् अतः सः स्वदन्तद्वयेन बकस्य कंठं दृढं गृहीतवान् वेदनाय रोदनं कुर्वन् सः वञ्चकः पकः मृतः धन्यवादः